स्तोत्रशतनाममालिका स्तोत्रम्। ओम अजः कविराजाचार्य आदित्यः परमेश्वरः प्रजापतिरनन्तश्च परमात्मा पितामहः दयालुर्दिव्य आकाशो न्यायकारी बृहस्पतिः ब्रह्मा ब्रह्म महादेवः सविता सत्य ईश्वरः शुक्राशुद्धखमानन्द शिवः शक्तिशनैश्चरः शंकरः शेष आत्मा च प्राणः प्राज्ञा सरस्वती मातरिश्वा च माता च भूमिरुक्रमः वायुरुद्रो यमो यज्ञो वरुणः श्रीर्विराड्वसुः अग्निरत्ता तदैर्दैवम् अनादिर्निर्गुणः प्रियः सगुणः सत्सुवर्णश्च अप्यन्तराय बुधस्तदा चन्द्रश्चिन्मित्रमाप्तश्च गरुत्मान् सर्वशक्तिमान् स्वयंभूर्भगवान् भोतारु पुरुषः प्रपितामहः अक्षरस्तजो यशो बन्धुः देवदेवी निरञ्जनः नित्यो नारायणः सूर्यः विश्वम्भरः पिता कालाः कालाग्निरन्नादः इन्द्र गणपतिर्गुरुः अन्नं ज्ञानं जलं राहुः कूटस्थः पृथिवीश्वराट् सर्वपूर्वो जगत्कर्ता मुक्तः लक्ष्मीश्च मङ्गलं बुद्धो हिरण्मयगर्भोऽयं कुबेरः केतुरर्यमा आदित्यो धर्मराजश्च निराकारस्तदैव च विष्णुर्विश्वेश्वरश्चैव कीर्तयतेयं जगत्प्रभुः प्रोक्तमेतत् प्रभोर्नामाप्नोष्टतरा पुनः कीर्तयन् स्मरणं कुर्वन्नेभिर्ध्यायन्त दैव च भगवन्तं जगन्मूर्तिं भक्तिमुक्तिप्रदं प्रभुं मनः शुद्धिमवाप्नोति लभते च परं पदम् इति अष्टोत्तरशतनाममालिका स्तोत्रम्।